श्रीमातङ्गी अष्टोत्तरशतनामावळे ॐ महामात्तमातङ्गिनीसिद्धिरूपायै नमः ॐ योगिन्यै नमः ॐ भद्रकाल्यै नमः ॐ रमाय नमः ॐ भवान्यै नमः ॐ भवप्रीतिदायै नमः ॐ भूतियुक्तायै नमः ॐ भवाराधितायै नमः ॐ भूतिसम्पत्कर्यै नमः ॐ धनाधीशमात्रे नमः ॐ धनागारदृष्ट्यै नमः ॐ धनेशार्चितायै नमः ॐ धीरवापिवराङ्ग्यै नमः ॐ प्रकृष्टप्रभारूपिण्यै नमः ॐ कामरूपप्रहृष्टायै नमः ॐ महाकीर्तिदायै नमः ॐ कर्णनाल्यै नमः ॐ कराळी भगाघोररूपायै नमः ॐ भगाङ्ग्यै नमः ॐ भगाह्वायै नमः ॐ भगप्रीतिदायै नमः ॐ भीमरूपाय नमः ॐ भवान्यै नमः ॐ महाकौशिङ्क्यै नमः ॐ कोशपूर्णाय नमः ॐ किशोरीकिशोरप्रियानन्दीहाय नमः ॐ महाकारणाकारणाय नमः ॐ कर्मशीलाय नमः ॐ कपालिप्रसिद्धाय नमः ॐ महासिद्धखण्डाय नमः ॐ मकारप्रियाय नमः ॐ मानरूपाय नमः ॐ महेश्यै नमः ॐ महोल्लासिनीलासलीलालयाङ्ग्यै नमः ॐ क्षमाक्षेमशीलायै नमः ॐ क्षपाकारिण्यै नमः ॐ अक्षयप्रीतिदायै नमः ॐ भूतियुक्ता भवान्यै नमः ॐ भवाराधितायै नमः ॐ भूतिसत्यात्मिकायै नमः ॐ प्रभोद्भासितायै नमः

ॐ कुण्डलाय नमः ॐ कामिनीकान्तयुक्ताय नमः ॐ कपालाचलाय नमः ॐ कालकोद्धारिण्यै नमः ॐ कदम्बप्रियायै नमः ॐ कोटरीकोटदेहाय नमः ॐ क्रमाय नमः ॐ कीर्तिदायै नमः ॐ कर्णरूपाय नमः ॐ काक्ष्म्यै नमः ॐ क्षमाङ्ग्यै नमः ॐ क्षयप्रेमरूपाय नमः ॐ क्षपाय नमः ॐ क्षयाक्षायै नमः ॐ क्षयाह्वायै नमः ॐ क्षयप्रान्तराय नमः ॐ क्षवत्कामिन्यै नमः ॐ क्षारिणी क्षारिणीक्षीरपूर्णाय नमः ॐ शिवाङ्गै नमः ॐ सकम्बरी सेकदेहाय नमः ॐ यज्ञाय नमः ॐ फलप्रासकाय नमः ॐ सकाह्वाय नमः ॐ अशकाह्वाय नमः ॐ सकाख्याय नमः ॐ शकाय नमः ॐ सकाक्षान्तरोषाय नमः ॐ सुरोषाय नमः ओम सुरेखाए नम ओं महाशेषयज्ञोपवीत प्रियाय नम ओं जयंत नम ओं जयाय नम ओं जती्य रूपा नम ओं जयांग्य नम ओं जपध्यानसंतुष्ट संाए नम ओं जय प्राणा नम ओं जय स्वर्ण नम ॐ जयज्ज्वालिनी यामिन्यै नमः ॐ याम्यरूपाय नमः ॐ जगन्मातृरूपाय नमः ॐ जगद्रक्षणाय नमः ॐ स्वधाशौषण्डताय नमः ॐ विलम्बाविलम्बाय नमः ॐ षडङ्गाय नमः ॐ महालम्बरूपासि नमः ஓம் பதாரிணிஹாரி நமஹாரிணியை நம மகாமா நம மங்கள பிரேம ஓம் நசும்பட்சி நம ஓம் ஓம் சும்பதர் பாபா நம ஓம் ஆனந்தபீஜாதிமுகஸ்வருயம் பதாய ॐ चण्डा प्रचण्डायै नमः ॐ महाचण्डवेगायै नमः ॐ चलच्च्यामराय नमः ॐ चामराचन्द्रकीर्तये नमः ॐ सुचामीकरा चित्रभूषोज्ज्वलाङ्ग्यै नमः ॐ सुसङ्गीतगीतायै नमः इति श्रीमातङ्गी अष्टोत्तरशतनामावळीः